बृहस्पते देव देवतानां गुरो प्रभो पुत्रबीजप्रदो नित्यं मम वंशं प्रवर्धय ज्ञानदीपप्रकाशेन धर्ममार्गप्रदर्शक अपुत्रत्वहरं नाथ सन्ततिं देहि मे विभो पीताम्बरधर श्रीमान् पीतपुष्पसमर्चित सन्तानसुखदं दानं कुरु मे करुणानिधे गुरुग्रहप्रभावेण यः पुत्रार्थं समर्चये तस्य गेहे वसेत् लक्ष्मी पुत्रपौत्रविवर्धिनी धर्मे च अर्थे च कामे च मोक्षे च गुरुसत्तम सन्ततिरूपसौभाग्यं शीघ्रं दापय मे प्रभो ऋषिदेवमनुष्याणां गुरुत्वेन विराजसे बीजरूपं महातेजः गर्भे मे सन्निधत्स्व भो शुक्लवारप्रभाते च यो धारा पठते नरः पुत्रसौख्यं सलभते नात्र कार्या विचारणा नामलेखरञ्जनो भक्तः श्रद्धाया ह्य पठेत् सदा तस्य वंशे भवेत् पुत्रः गुणशीलो महाबलः बृहस्पतिप्रसादेन बाधा सर्वाः प्रणश्यन्ति क्लेशशोकविनाशाय पुत्ररत्नं प्रयच्छ मे इति पुत्प्रेष्टिधाराया फलश्रुतिमिदं शुभं पठितव्यं विशेषेण गुरुकृपाफलप्रदम्